నమస్కారం. శాస్త్ర శ్రీరామ అష్టోత్తర శతనామావళి స్తోత్రాణి పఠనం. తుమరాడ జగన్నాథ శాస్త్రి. ఓం శ్రీరామో రామచంద్రశ్చ రామభద్రశ్చ శాశ్వతః రాజీవలోచన శ్రీమాన్ రాజేంద్రో రఘుపుంగవః జానకీ వల్లభో జైత్రో జితమిత్రో జనార్దనః విశ్వామిత్ర ప్రియోదాంతః शरण्यत्राणतत्परः पालिप्रमथनो वाङ्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतफलः सदा हनुमदाश्रयः कौसल्येयः करध्वंसी विराधवधपण्डितः विभीषणपरित्रात दशग्रीवशिरोहरः सप्ततालप्रभेत्ता च हरकोदण्डखण्डनः जामदग्न्यमहादर्पदलन स्ताटङ्कान्तकृत् वेदान्तपारो वेदात्मा भवबन्धैकभेषज दूषणत्रिशिरोरिश्च त्रिमूर्तिस्त्रिगुणस्त्री त्रिविक्रमस्त्रिलोकात्म पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वी दण्डकारण्यपासकृत् अहल्या पावनश्चैव पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितलोभो जगद्गुरुः वृक्षवानरसङ्घाती चित्रकूटसमाश्रयः जयन्तत्राणवरदः सुमित्रापुत्रसेवितः सर्वदेवाधिदेवश्च मृतवानरजीवनः मायामारीच हन्ता च महाभागो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसत्तमः महायोगी महोदारः सुग्रीवस्थिरराज्यदः सर्वपुण्याधिकफल स्मृतसर्वाघनाशनः आदिपुरुषो महापुरुषः परमपुरुषस्तद पुण्योदयो महासारः पुराणपुरुषोत्तमः स्मितवक्त्रो मितभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तरः मायामानुषचारित्रो महादेवाभिपूजितः सेतुकृज्ञितवारीशः सर्वतीर्थमयो हरिः श्यामाङ्गसुन्दरशूरः पीतवासाधनुर्धरः सर्वयज्ञाधिपो यज्ञो जरामरणवर्जितः शिवलिङ्गप्रतिष्ठात सर्वाघगणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परञ्ज्योति परन्धाम पराकाशपरात्परः परेशपारगपारः सर्वभूतात्मकः शिवः इति श्रीरामचन्द्रस्य नाम्ना अष्टोत्तरं शतं गुह्यात् गुह्यतरं देवी तव स्नेहात् प्रकीर्तितम्। ओम